आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। जयच्छति बलो रामो लक्ष्मणस्य महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिफलं भवेत् शिलाभिस्तु प्रणतः पादपैश्च सहस्रशः। अर्धयित्वा पुरीं लङ्काम् अभिवाज्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वरक्षसां। धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यधि पौरुषे च पतिद्वन्द्वः शरैनं जहि रावणिं। तपस्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। ॐ रामाय नमः। ॐ रामाय नमः। ॐ हं हनुमते नमः। अस्मद्गुरुभ्यो नमः। మిత్రులందరికీ నమస్కారం. భక్తిపథం 6457 ఛానల్కు స్వాగతం. సుందరకాండ శ్లోక పఠన కార్యక్రమం మొదలై ఈరోజు 60వ రోజు. ఈరోజు 58వ సర్గను చదువుదాం. ఈ సర్గలో హనుమంతుడు సీతాన్వేషణ వృత్తాంతాన్ని వానరులకు చెప్పటాన్ని వర్ణించారు. శ్లోకాలు చదువుదాం. ఓం రాం రామాయ నమః. ఓం హం హనుమతే నమః. అస్మద్గురుభ్యో నమః. తతస్తస్య గిరే శృంగే మహేంద్రస్య మహాబలాః హనుమత్ప్రముఖాః ప్రీతిం హరయో జగ్మురుత్తమాం. ప్రీతిమత్సూపవిష్టేషు వానరేషు మహాత్మసు తం తతః ప్రీతిసంహృష్టః ప్రీతిమంతం మహాకపిం జాంబవాన్ కార్యవృత్తాంతం అపృచ్ఛత నీలాత్మజం. కథం దృష్ట్వా త్వయా దేవీ కథం వా తత్ర వర్తతే తస్యాం వా స కథం వృత్తః క్రూరకర్మా దశాననః. తత్వతః సర్వమేతన్నః ప్రభ్రూహి త్వం మహాకపే. సమ్మార్గితా కథం దేవీ కించ సా ప్రత్యభాషత. శ్రుతార్థాశ్చింతయిష్యామో భూయః కార్యవినిశ్చయం. యశ్చార్థస్తత్ర వక్తవ్యో గతైరస్మాభిరాత్మవాన్ రక్షితవ్యం చ యత్తత్ర తద్భవాన్ వ్యాకరోతు నః. సనియుక్తస్తతస్తేన సంప్రహృష్టతనూరుహः ప్రణమ్య శిరసా దేవ్యై సీతాయై ప్రత్యభాషత. ప్రత్యక్షమేవ భవతాం మహేంద్రాగ్రాత్ ఖమాప్లుతః ఉదతేర్దక్షిణం పారం కాంక్షమాణः సమాహితः. గచ్చతశ్చ హి మే ఘోరం విఘ్నరూపమివాభవత్ కాంచనం శిఖరం దివ్యం పశ్యామి సుమనోహరం. స్థితం పంథానమానృచ్య మేనే విఘ్నం చ తం నగం ఉపసంగమ్య తం దివ్యం కాంచనం నగసత్తమం. కృతా మే మనసా బుద్ధిః భేత్తవ్యోయం మయేతి చ ప్రహతం చ మయా తస్య లాంగూలేన మహాగిరేః. శిఖరం సూర్యసంకాశం వ్యశీర్యత సహస్రధా వ్యవసాయం చ తం బుద్ధ్వా సహోవాచ మహాగిరిః. పుత్రేతి మధురాం వాణీం మనః ప్రహ్లాదయన్నివ. పితృవ్యం చాపి మాం విద్ధి సఖాయాం మాతరీశ్వరः. మైనాకమితి వాక్విఖ్యాతం
निवसन्तं महोदधौ पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमाः छन्दतः पृथिवीं चेरुः बाधमानाः समन्ततः श्रुत्वा नगानां चरितं महेन्द्रः पाकशासनः विच्छेद भगवन् पक्षान् वज्रेणैषां सहस्रशः अहन्तु मोक्षितस्तस्मात् तनपित्रा महात्मना अहन्तु मोक्षितस्तस्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे। रामस्य च मया साह्ये वर्तितव्यमरिन्दम रामो धर्मभृतां श्रेष्ठो महेन्द्रसमविक्रमः एतत् श्रुत्वा वचस्तस्य मैनाकस्य महात्मनः कार्यमावेज्य तु गिरेः उद्यतं च मनो मम तेन चाहमनुज्ञातो मैनाकेन महात्मना स चाप्यन्तर्हितः शैलो मानुषेण वपुष्मता शरीरेण महाशैलः शैलेन च महोदधौ उत्तमं जवमास्थाय शेषं पन्थानमास्थितः ततोऽहं सुचिरं कालं वेगेनाभ्यगमं पथि ततः पश्याम्यहं देवीं सुरसां नागमातरं समुद्रमध्ये सा देवी वचनं मामभाषत मम भक्षप्रतिष्ठस्य स्वं मम भक्षप्रतिष्ठस्त्वम् अमरैर्हरिसत्तम अतस्त्वां भक्षयिष्यामि विहितस्त्वं चिरस्व मे। एवमुक्तः सुरसया प्राञ्जलिः प्रणतः स्थितः विवर्णवदनो भूत्वा वाक्यं चेदमुदीरयं रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया च परन्तपः तस्य सीता हृता भार्या रावणेन दुरात्मना तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्तुं सत्यं श्रुतिश्रोणिमि ते आगमिष्यामि ते वक्तुं सत्यं प्रतिशृणोमि ते। एवमुक्ता मया साधु सुरसा कामरूपिणी अब्रवीन्नातिवर्णे वर्तेत कश्चिदेष वरो मम एवमुक्तः सुरसया दशयोजनमायतः ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु मत्प्रमाणानुरूपं च व्याधितं तु मुखं तया तद्दृष्ट्वा व्याधितं चास्यं ह्रस्वं ह्यकरवं वपुः तस्मिन् मुहूर्ते च पुनः बभूवाङ्गुष्ठमात्रकः अभिपच्याशु तद्वक्त्रं निर्गतोऽहं तत्क्षणात् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः अर्थसिद्धै हरिश्रेष्ठ गच्छ सौम्ये यथा सुखं समानय च वैदेहीं राघवेण महात्मना सुखी भव महाबाहो प्रीतास्मि तव वानर ततोऽहं साधु साध्वीति सर्वभूतैः प्रशंसितः ततोऽन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छाया मे निगृहीता च न च पश्यामि किञ्चन सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न किञ्चित् तत्र पश्यामि येन मे पहृता गतिः ततो मे बुद्धिरुत्पन्ना किन्नाम गमने मम ईदृशो विघ्न उत्पन्नो रूपं यत्र न दृश्यते अधोभागेन मे दृष्टिः
शोचता पातिता मया ततो द्राक्षमहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादम् उक्तोऽहं भीमया तया अवस्थितमसम्भ्रान्तम् इदं वाक्यमशोभनं क्वासिगन्ता महाकाय क्षुतितायाममेप्सिता भक्षः प्रीणय मे देहं चिरमाहारवर्जितं बाढमित्येव तां वाणीं प्रचगृह्णामहं ततः अस्य प्रमाणादधिकं तस्याः कायमपूरयं तस्याश्चास्यं महद्भीमं वर्धते मम भक्षणे न च मां साधु बुभुथे मम न वा निकृतं कृतं ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि सभक्स्थलं सा विसृष्टभुजा भीमा पपात लवणाम्भसी मया पर्वतसङ्काश निकृत्तहृदया सती शृणोमि खगतानां च सिद्धानां चारणैः सह राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता। तां हत्वा पुनरेवाहं कृच्छमाच्चैकं स्मरन् गत्वा चाहं महदाध्वानं पश्यामि नगमण्डितं दक्षिणं तीरमुदधेः लङ्का यत्र च सा पुरी अस्तं दिनकरे याते रक्षसां निलयं पुरं प्रविष्टो हमविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तघनसन्निभा अट्टहासं विमुञ्चन्ति नारीकाप्युत्थिता पुरः जिघांसन्तीं ततस्तान्तु ज्वलदग्निशिरोरुहां सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरी वीर निर्जिता विक्रमेण ते यस्मात् तस्माद् विजेतासि सर्वरक्षांस्य शेषतः तत्राहं सर्वरात्रं तु विचिन्वन् जनकात्मजां रावणान्तःपुरगतो न चापश्यं सुमध्यमां ततः सीतामपश्यंस्तु रावणस्य निवेशने शोकसागरमासाद्य नपारमुपलक्षे शोचता च मया दृष्टं प्राकारेण समावृतं काञ्चनेन विकृष्टेन गृहोपवनमुत्तमं सप्राकारमवप्लुत्य पश्यामि बहुपादपम् अशोकवनिका मध्ये शिंशुपा पादपो महान् तमारुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरे शिंशुपावृक्षात् पश्यामि वरवर्णिनीं श्यामां कमलपत्राक्षीम् उपवासकृशाननां तदेकवासः संवीतां रजोध्वस्तशिरोरुहां शोकसन्तापदीनाङ्गीं सीतां भर्तृहिते स्थितां राक्षसीभिर्विरूपाभिः क्रूराभिरभिसंवृतां मांसशोणितभक्षाभिः व्याघ्रीभिर्हरिणीमिव सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः एकवेणीधरा दीना भर्तृचिन्तापरायणा भूमिशय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया कथं चिन्मृगशावाक्षी तूर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव शिंशुपावृक्षे पश्यन्नहमवस्थितः ततो हलहलाशब्दं काञ्चीनूपुरमिश्रितं शृणोम्यधिकगम्भीरं रावणस्य निवेशने
ततोऽहं परमोद्विग्नः स्वं रूपं प्रतिसंहरन् अहं तु शिंशुपावृक्षे पक्षीव गहने स्थितः ततो रावणदाराश्च रावणश्च महाबलः तं देशं समनुप्राप्त यत्र सीता भवत्स्थिता तं दृष्ट्वाथ वरारोह सीतारक्षो गणेश्वरं सङ्कुच्योरुस्तनौ पीनौ बाहुभ्यां परिरभ्य च वित्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः तामुवाच दशग्रीवः सीतां परमदुःखिताम् अवाक्षिराः प्रपतितो बहुमन्यस्य मामिति दर्पान्मां यदि चेत् त्वं तु दर्पान्मां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते पास्यामि रुधिरं तव एतत् श्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीतावचनमुत्तमं राक्षसाधमरामस्य भार्याममिततेजसः इक्ष्वाकुकुलनाथस्य स्नुषां दशरथस्य च अवाच्यं पदतो जिह्वा कथं न पतिता तव किं स्विद्वीर्यं तव नार्य यो मां भर्तुरसन्निधौ। अपहृत्या गतः पाप तेनादृष्टो महात्मना न त्वं रामस्य सदृशो दास्यस्य नयुष्यसे अजेयः सत्यवादी च रणश्लाघी च राघवः जानक्या परुषं वाक्यमेव मुक्तो दशाननः जज्वाल सहसा कोपात् चिन्तास्थ इव पावकः विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धः स्त्रीभिर्हाः कृतं तदा स्त्रीणां मध्यात् मैथिलीं हन्तुमारब्धः स्त्रीभिर्हाः कृतं तदा स्त्रीणां मध्यात् समुत्पत्य तस्य भार्या दुरात्मनः वरामण्डोदरी नाम तया स प्रतिषेधितः उक्तश्च मधुरां वाणीं तया स मदनार्दितः सीतया तव किं कार्यं महेन्द्र समविक्रम मया सह रमस्वार्य मद्विशिष्टा न जानकी देवगन्धर्वकन्याभिः यक्षकन्याभिरेव च सार्धं प्रभो रमस्वेह सीतया किं करिष्यति ततस्ताभिः समेताभिः नारीभिः स महाबलः प्रसाद्य सहसानीतो भवनं स्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीतां निर्भर्त्सयामासुः वाक्यैः क्रूरैः सुदारुणैः तृणवद्भाषितं तासां गणयामास जानकी गर्जितं च तदा तासां सीतां प्राप्य निरर्धकं वृथा गर्जितनिश्चेष्ट राक्षस्यः पिशिताशनाः रावणाय शशंसुस्ताः सीताध्य वसितं महत् ततस्ताः सहिताः सर्वा विहताशा निरुद्यमाः परिक्षिप्य समन्तात् तां निद्रावशमुपागताः तासु चैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं दीना पशुशोच सुदुःखिता तासां मध्यात् समुत्थाय त्रिजटा वाक्यमब्रवीत् आत्मानं खादत क्षिप्रं न सीता विनशिष्यति जनकस्यात्मजा साध्वी स्नुषा दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षिणः रक्षसां च विनाशाय भर्तुरस्या जयाय च।
अलमस्मात् परित्रातुं राघवाद्राक्षसीगणम् अभियाचानुवैदेहीम् एतद्धि मम रोचते यस्याह्येवं विधस्वप्नो दुःखितायाः प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यमुत्तमम् प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा अलमेषा परित्रातुं राक्षस्यो महतो भयात् ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तद्यं भवेयं शरणं हि वः तां चाहं तादृशीं दृष्ट्वा सीताया दारुणं दशां चिन्तयामास विक्रान्तो न च मे निर्वृतं मम मनः सम्भाषणार्थं च मया जानक्याश्चिन्तितो विधिः इक्ष्वाकूणां हि वंशस्तु ततो मम पुरस्कृतः श्रुत्वा तु गदितां वाचं राजर्षिगणपूजितां प्रत्यभाषत मां देवी बाष्पैः पीतलोचना कस्त्वं केन कथं चेह प्राप्तो वानरपुङ्गव काचरामेण ते प्रीतिः तन्मे शंसितुमर्हसि तस्यास्तद्वचनं श्रुत्वा ह्यहमप्यब्रवं वचः देवी रामस्य भर्तुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतं भर्त्राहं प्रेषितस्तुभ्यं रामेण क्लिष्टकर्मणा इदं च पुरुषव्याघ्रः श्रीमान् दाशरथिः स्वयं अङ्गुलीयमभिज्ञानम् अदात् तुभ्यं यशस्विनी तदिच्छामि त्वया ज्ञप्तं देवि किं करवाण्यहं रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतच्छ्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्साद्य राघवो मां नयत्विता प्रणम्य शिरसा देवीं हमार्यामनिन्दितां राघवस्य मनोह्लादम् अभिज्ञानमयाशिषम् अथ मामब्रवीत् सीता गृह्यतामयमुत्तमं मणिर्येन महाबाहु रामस्याम् अधमामब्रवीत् सीता गृह्यतामयमुत्तमः मणिर्येव महाबाहु रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोह मणिप्रवरमद्भुतं प्रायच्छत् परमोद्विग्न वाचान मां सन्दिदेशः ततस्तस्यै प्रणम्याहं राजपुत्यै समाहितः प्रदक्षिणं परिक्रामं ह्याभ्युद्गतमानसः उक्तोऽहं पुनरेवेदं निश्चित्य मनसा तया हनुमन् मम वृत्तान्तं वक्तुमर्हसि राघवे यथा श्रुत्वैव न चिरात् तावुभौ रामलक्ष्मणौ सुग्रीवसहितौ वीरौ उपेयातां तथा कुरु यद्यन्यथा भवेदेतत् द्वौ मासौ जीवितं मम न मां द्रक्ष्यति काकुत्सो
म्रियेत्साह मनाधवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषमनन्तरं ततो वर्धतमेकायः तदा पर्वतसन्निभः युद्धकाङ्क्षी वनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तत्रस्तं मृगद्विजं प्रतिबुध्य निरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागताः क्षिप्रं रावणाय चक्षिरे राजन्वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यविज्ञाय तव वीर्यं महाबल दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वधमाज्ञापया क्षिप्रं यथासौ विलयं व्रजेत्। तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा वृषदुर्जयाः राक्षसाः किङ्करा नाम रावणस्य मनोमगाः तेषामशीतिसहस्रं शूलमुद्गरपाणिनां मया तस्मिन् वनोद्देशे परिघेण विषूदितं तेषां तु हतशेष ये ते गत्वा लघुविक्रमाः निहतं च महत् सैन्यं रावणाय चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमं तत्रस्थान् राक्षसान् हत्वा शतं स्तम्भेन वै पुनः ललामभूतो लङ्कायाः स वै विध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालिनमादिशत् राक्षसैर्बहुभिस्तार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं रणकोविदं परिघेणातिघोरेण सूदयामि सहानुगं तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नान् प्रेषयामास रावणः परिघेणैव तान् सर्वान् नयामि यमसादनं मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः तानहं सहसैन्यान् वै सर्वानेवाभ्यसूदयं ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिः राक्षसैर्सार्धं प्रेषयामास रावणः तन्तुमन्दोदरीपुत्रं कुमारं रणपण्डितं सहसाखं समुत्क्रान्तं पादयोश्च गृहीतवान् चर्मासिनं शतगुणं भ्रामयित्वा व्यपेशयं तमक्षमागतं भग्नं निशम्य स दशाननः तत इन्द्रजितं नाम द्वितीयं रावणस्सुतं व्याधिदेश सुसंक्रुद्धो बलिनं युद्धदुर्मदम् तच्चाप्यहं बलं सर्वं तं च राक्षसपुङ्गवं नष्टौजसं रणे कृत्वा परं हर्षमुपागमं महतापि महाबाहुः प्रचयेव महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः सोऽविशक्ष्यं हि मां बुद्ध्वा स्वबलं चावमर्दितं ब्राह्मेणास्त्रेण स तु मां प्राबध्नाच्छातिवेगितरः रज्जुभिश्चाभिबध्नस्ति ततो मां तत्र राक्षसः रावणस्य समीपञ्च गृहीत्वा मामुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वधं तत्सर्वं च मया तत्र सीतार्ध
मिति जल्पितम् अस्याः संदर्शनाकांक्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौ रसः पुत्रो वानरो हनुमानहं रामदूतं च मां विद्धि सुग्रीवसचिवं कपिं सोऽहं दूत्येन रामस्य त्वत्सकाशमिहागतः शृणु चापि समादेशं यदहं ब्रवीमि ते राक्षसेश हरीशस्त्वां वाक्यमाह समाहितं सुग्रीवश्च महातेजाः सत्वां कौशलमब्रवीत् धर्मार्थकामसहितं हितं पद्यमुवाच वसतो ऋष्यमूके मे पर्वते विपुलद्रुमे राघवो रणविक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राज्ञा भार्या मे रक्षसा हृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै वालिनश्च वधं प्रति तत्र साहाय्य हेतोर्मे समयं कर्तुमर्हसि वालिना हृतराज्येन सुग्रीवेण महाप्रभुः चक्रेऽग्निसाक्षिकं सख्यं राघवः सह लक्ष्मणः तेन वालिनमुत्पाट्य शरेणैकेन संयुगे वानराणां महाराजः कृतः प्लवतां प्रभुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मनात्विहः तेन प्रस्थापितस्तुभ्यं समीपमिह धर्मतः क्षिप्रमानीयतां सीता दीयतां राघवाय च यावन्न हरयो वीरा विधमन्ति बलं तव वानराणां प्रभावो हि न केन विदितः पुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्त्वाम् आहेत्यभिहितो मया मामैक्षत ततः क्रुद्धः चक्षुषा प्रदहन्निव तेन वध्योः माज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावमविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य भ्राता महामतिः तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूल त्यज्यतामेष निश्चयः राजशास्त्रव्यपेतो हि मार्गः संसेव्यते त्वया दूतवध्या न दृष्टा हि राजशास्त्रेषु राक्षस दूतेन वेदितव्यं च यथार्थं हितवादिना सुमहत्यपराधेऽपि दूतस्यातुलविक्रम विरूपकरणं दृष्टं नवधोऽस्तीति शास्त्रतः विभीषणेनैव मुक्तो रावणः सन्दिदेशतान् राक्षसानेतदेवास्य लाङ्गूलं दह्यतामिति ततस्तस्य वचः श्रुत्वा मम पुच्छं समन्ततः वेष्टितं शनवल्कैश्च जीर्णैः कार्पासजैः पटैः राक्षसाः सिद्धसन्नाहाः ततस्ते चण्डविक्रमाः तदा दहन्तमे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः बद्धस्य बहुभिः पाशैः यन्त्रितस्य च राक्षसैः न मे पीडा भवत्काचित् दिदृक्षोर्नगरीं दिवा ततस्ते राक्षसाश्चूरा बद्धं मामग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागताः ततोऽहं सुमहाद्रूपं संक्षिप्य पुनरात्मनः विमोचयित्वा तं बन्धं प्रकृतिस्थः स्थितः पुनः आयसं परिघं गृह्य
तानि रक्षां स्यसूदयं ततस्तन्नगरद्वारं वेगेन प्लुतवाहनं ततस्तन्नगरद्वारं वेगेन प्लुतवानहं पुच्छेन च प्रदीप्तेन तां पुरीं साट्टगोपुरां देह दहाम्यहमसम्भ्रान्तो युगान्ताग्निरिव प्रजा विनष्टा जानकी व्यक्तं न ह्यदग्धः प्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्का दग्धा सीता न संशयः रामस्य हि महत्कार्यं मयेदं वितथीकृतम् इति शोकसमाविष्टः चिन्तामहमुपागतः अथाहं वाचमश्रौषं चारणानां शुभाक्षरां जानकी न च दग्धेति विस्मयोदन्तभाषितां ततो मे बुद्धिरुत्पन्ना श्रुत्वा तामद्भुतां गिरिं अदग्धा जानकीत्येवं निमित्तैश्चोपलक्षिता दीप्यमाने तुलाङ्गूले न मां दहति पावकः हृदयं च प्रहृष्टं मे वातास्रभिगन्धिनः तैर्निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैः अभवं हृष्टमानसः पुनर्दृष्ट्वा च वैदेहीं विसृष्टश्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमहं पुनः प्रतिप्लवनमारेभे युष्मद्दर्शनकाङ्क्षया ततः पवनचन्द्रार्कसिद्धगन्धर्वसेवितं पन्थानमहमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेण भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतत् सर्वं मया तत्र यथा वदुपपादितम् एतत् सर्वं मया तत्र यथा वदुपपादितं तत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे 58 सर्गः। ॐ राम रामाय नमः। ॐ हम हनुमते नमः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। श्रेयःकान्ताय कल्याणिधेयनिधेयिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलं कोसलेन्द्राय महने गुणात्मने चक्रवर्तितनुजाय सार्वभौमाय मङ्गलं। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव। श्रीराघव नमोऽस्तुते। आत्मा त्वं क्षितिजामतिः सहचराः प्राणाः शरीरं गृहं पूजाते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वागिरो यद्यत्कर्म करोमि तत्तदखिलं रामास्तुते पूजनम्। ॐ राम रामाय नमः। ॐ हम हनुमते नमः। सर्वे जनाः सुखिनो भवन्तु। ॐ